प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकं भक्तावासं स्वरे नीचं आयुष्कामादीपये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं भीष्मलिङ्गाक्षं गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं द्वितीयकमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमन्तो विनायकम् एकादशं गणपतिं च द्वादशन्तो गजाननं द्वादशैतानि नामानि त्रिशंचं यः पठि नरः न च विघ्नात् तास सर्वसिद्धिवरं परम्. Thank you.